हरि ओम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। सर्वेभ्यः नमः। व्यासविरचिता महाभारतान्तर्गत विष्णुसहस्रनामस्तोत्रम्। एतस्यापि प्रतिपदार्थं पूर्वं वयं कृतवन्तः। तत्र मम विद्यार्थिनः पृष्टवन्तः इति। तत्र कोविड् समये एतस्य मुद्रणम् आसीत्। तस्यापि कानिचन सेलेक्टेड् आडियोस् अत्र आरोसूर्य मध्ये अप्लोड् कुर्वन्तः स्मः। एतदपि उपयोगं कुर्वन्तु इति प्रार्थये। एतस्य मूलं शङ्करभाष्यं, किन्तु एत अर्थकथनसमये व्याकरणविषये किमपि विशेष अवधानं किमपि नासीत्। बालाः सरलसंस्कृतेन एतस्य अवगमनं प्राप्नुयुः, ते అవగచ్చంతు इति एव प्रयत्नः आसीत्। अतः తెలుగు వాళ్ళు కూడా యత్కించిత్ సంస్కృత జ్ఞానం అస్తి చేదపి, ఏమాత్రం సంస్కృత జ్ఞానం ఉన్నవాళ్ళు కూడా ఇది అర్థం చేసుకోగలరు, వాళ్ళు కూడా వినే ప్రయత్నం చేయొచ్చు. అందుకని ఈ విష్ణు కానీ అద్భుతంగా ఉందండి ఇది కూడా. అందుకని విష్ణు సహస్రనామ స్తోత్రం కూడా అందరూ కూడా ఆదరిస్తే చాలా బాగుంటుంది. శంకరాచార్యుల గారి భాష్యం ఆధారంగా చేసుకున్నాం కనుక ఇందులో అక్కడక్కడ ఉపనిషత్తుల విషయం, వేద విషయాల్లో కూడా చర్చలు వచ్చాయి. శృతి స్మృతి రెండు కూడా తలుచుకుంటూ చేశాము. కాకపోతే పిల్లలతోటి చర్చిస్తూ జరిగినట్టుగా ఉంటాయి. అక్కడక్కడ కొంచెం ఏదో కాస్త వినోదంగా మాట్లాడుకున్నవి ఉంటాయి, వాళ్ళు అడిగిన వాటికి సందేహాలు నివృత్తి చేసినవి ఉంటాయి. అందుకని సాధారణంగా ఇది కూడా అందరూ కూడా ఆస్వాదించగలరు, మీ అందరికీ ఉపయోగపడాలి అని కోరుకుంటూ ఇది కూడా పంపిస్తున్నాము. శ్రద్ధగా వినగలరు. నమో నారాయణాయ. ద్వాత్రింశత్ త్రయస్త్రింశత్ ఓకేనా? భూత భవ్య భవన్నాదః పవనః పావనో నలః కామః కామకృత్కాంతః కామః కామప్రదః ప్రభుః. తత్ సర్వే స్మరంతి వా? తత్ వస్తుతః తత్ తస్య అనంతరమపి సమాప్తం ఇతి అహం చింతయామి. 32 एव मान्यम्. 32 एव वक्तव्यं वा? 32 उक्तम्. उक्तं तदेव. अतः 33 मध्ये एकं पदम् उक्तवती, तदा 300 सप्ताह समाप्ताः इति उक्तवती. तर्हि 33 वदामि वा 33 वदामि वा? सर्वेपि वदन्ति चेत् शृण्वन्ति इति अर्थः. अब्बा युगादिकृद् युगावर्तः नैकमायो महाशनः अदृश्यो अव्यक्तरूपश्च सहस्रजित् अनन्तजित्. सर्वे शृण्वन्ति वा? उषा अपि अस्ति खलु? हरि ओम्. म्यूट्, सर्वे म्यूट् दृश्यते मम. अच्छा सा अस्ति चेत् पर्याप्तं. शृणोति वा इति? ओके भवतु. युगाधिकृत् इत्युक्ते अत्र युग यदा द्वापरयुगं त्रेतायुगम् इत्यादयः युगाः ये सन्ति तेषाम् आरम्भम् अपि एषः एव करोति. एषः एव युगादीनाम् आरम्भम् अपि అంటే నిర్మాణం వా ఏషः एव करोति. युगावर्तः युगानां परिवर्तनम् इत्युक्ते चालयति युगान्. ओके, युगानां चालकः अपि वर्तयति अपि एषः. नैकमायः न एकः मायः इत्युक्ते अनेक माया स्वरूपः. ओके, एतस्मिन् बहुमायाः सन्ति. महाशनः, अशनः इत्युक्ते पूर्वं बहुवारम् आगतम्. अशनः इत्युक्ते वस्तुतः खादति इति, भोजनम् इति अर्थः. अशनम् इति अत्र महा अशनः इत्युक्ते बहु खादति इति. अत्र बहु भगवान् किं खादति इत्युक्ते कल्पान्ते प्रलयकाले सर्वान् संहरति. सर्वान् सः तत्र हननं करोति इत्युक्ते आस्वादयति इति. अदृश्यः, द्रष्टुं न योग्यः.
ओके यदा इदानीम् उषा अस्ति तदा दृश्यते वा न दृश्यते न शृणोति न श्रोतुं शक्यते भवति इदानीम् अदृश्यः इत्युक्ते द्रष्टुं द्रष्टुं न योग्यः इति अव्यक्तरूपः तस्य एकः निमित्तः इत्युक्ते एकः निर्दिष्टः आकारः नास्ति इत्युक्ते तस्य ओके अव्यक्तरूपः इत्युक्ते एकः आकारः नास्ति इत्युक्ते कः अर्थः निर्विकारः इति ओके आकारः नास्ति इति निर्विकारः इति वक्तुं शक्यते सहस्रजित् अनन्तजित् पश्यतु सहस्रजित् इत्युक्ते सहस्रजनान् जयति इत्युक्ते राक्षसान् जयति ओके राक्षसानाम् उपरि जयं प्राप्नोति अनन्तजित् इत्युक्ते एतस्य शक्तिः अनन्ता शक्तिः अनन्तशक्तिमान् ओके अतः युद्धमपि क्रीडा एव करोति ओके अनन्तजित् इत्युक्ते सर्वं जितवान् ओके सहस्रजित् इत्युक्ते सहस्रादयः सहस्रादीन् राक्षसान् जितवान् इत्यादि अर्थः स्पष्टं वा स्पष्टं युगादिकृत् युगादीनाम् आरम्भकः युगावर्तः युगान् आवर्तयति चालयति नैकमायः न एकः मायः इत्युक्ते बहु मायास्वरूपः महाशनः महाकल्पान्ते सर्वान् सः खादति ओके गिलति मिङ्गडं सर्वान् गिलति इति अदृश्यः द्रष्टुं न योग्यः इत्युक्ते सर्वेषां कृते द्रष्टुं न योग्यः इति ओके पवित्रः इति कृत्वा ये द्रष्टुम् इच्छन्ति ये तपः कुर्वन्ति तेषां कृते तस्य एकः आकारः स्वरूपः नास्ति अव्यक्तरूपः निर्विकारस्वरूपः सहस्रजित् सहस्राधिकान् राक्षसान् जितवान् अनन्तजित् अनन्तशक्तिमान् अतः बहु युद्धमपि क्रीडा इव करोति इति ओके इष्टो अविशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुः महीधरः इत्युक्ते इष्टः एषः सर्वेषां कृते परमानन्दं ददाति अतः सर्वे एतम् इच्छन्ति ओके इष्टस्वरूपः ओके अविशिष्टः इत्युक्ते अत्र सर्वेषु अत्र समानरूपेण अपि सर्वेषु अपि एषः अस्ति इति कारणात् विशिष्टः अपि न एषः सर्वसामान्यः शिष्ट इष्टः शिष्टः इत्युक्ते मुनयः सत्पुरुषाः इत्यादयः शिष्टाः शिष्टानाम् इष्टः ओके शिष्टजनाः एतम् इच्छन्ति शिष्ट इष्टः शिखण्डी शिखा अत्र शिखा इत्युक्ते मयूरः इति अर्थः नेमलि मयूरस्य एका पिञ्छं वयं वदामः किल एकं भवति तत् एषः धरति शिखण्डी नहुषः ओके नहुषः यस् इत्युक्ते सः तस्य मायया सर्वान् प्राणान् अपि बध्नाति वयं भगवद्गीतां गच्छामः अपि तदेव आगच्छति ओके माया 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 किमर्थं माया करोति किमर्थं माया मध्ये भवान् अस्ति इति पुनः अस्मान् सः पनिष्मेण्ट् ददाति इति न जानीमः सर्वमपि तस्य माया एव
सृष्टिः सर्वमपि अतः सः अपि अत्र माया स्वरूपः नहुषः इत्युक्ते मायया जनान् बध्नाति ओके ओके मायया जनान् अथवा प्राणीः बध्नाति वृषः धर्मबद्ध कामान् पूरयति पूर्वमपि पठितवन्तः वृषः इत्युक्ते धर्मान् क्रोधः क्रोधं नाशयति कस्य क्रोधं सत्पुरुषाणां यदि कदाचित् कोपः भवति तेषां कोपं दूरं करोति किमर्थम् इत्युक्ते यदि कस्यापि कोपस्वभावः यदि अधिकः अस्ति तर्हि ते किं वदन्ति अरे मम कोपं न्यूनं भवतु इति प्रार्थयन्ति किल मम कोपस्वभावः न भवतु इति तादृशा हनन्ति वा क्रोधः हनति कोपस्य हननं करोति पुनः अन्यत् पश्यतु क्रोधकृत् कर्ता इत्युक्ते क्रोधेन राक्षसान् संहरति राक्षससंहारसमये एषः क्रोधम् आनयति स्वयं ओके एतस्य कोपं सः स्वयं आनयति आनीय क्रोधकृत् भूत्वा कर्तयति कं कर्तयति राक्षसान् हननं करोति कर्तयति विश्वबाहुः विश्वं सर्वमपि तस्य बाहुः व्याप्ताः सन्ति महीधरः मही इत्युक्ते भूमि भूमिं धरति यस् इष्टः ओके सर्वे एतम् इच्छन्ति अविशिष्टः सर्वेषु समानः अस्ति अतः एषः विशिष्टः नास्ति सर्वेषु समानतया अपि व्यवहारं करोति शिष्ट इष्टः शिष्टजनः शिष्टुలు అంటే ఎవరండి మునులు ఋషులు సజ్జనः ఏతే ఏతం ఇచ్ఛन्ति నహుషः మాయయా భూతాని ఇత్యుక్తే ప్రాణీः బధ్నాతి ఓకే వృషः धर्मबद्ध कामान् पूरयति क्रोधः क्रोधं नाशयति क्रोधकृत् कर्ता कोपेन राक्षसान् नाशयति कर्तयति ओके विश्वबाहुः विश्वं सर्वं तस्य बाहुः सन्ति तस्य भुजाः व्याप्ताः सन्ति महीधरः भूमिं धरति स्पष्टं वा अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः अच्युतः इत्युक्ते अस्मिन् कोऽपि भेदरहितः किं भेदः इत्युक्ते बाल्यतः 6 स्तराः भवन्ति इत्युक्ते जननं वर्धनम् अनन्तरं वृद्धाप्यम् ओके एवं यत् शरीरेषु यत् अस्ति तादृशं परिवर्तनम् अस्मिन् न भवति अतः अच्युतः ओके भावविकाररहितः एतस्मिन् विकाराः न सन्ति न भवन्ति ओके प्रथितः इत्युक्ते प्रसिद्धः ओके कुत्र प्रसिद्धः जगतः सृष्टि इत्यादि सृष्टिं करोति रक्षणं करोति शिक्षणं करोति सर्वमपि करोति अतः एषः प्रथितः इत्युक्ते प्रसिद्धः ओके प्राणः इत्युक्ते सूक्ष्मरूपः सर्वेषु प्राणेषु प्राणस्वरूपः एषः एव
प्राणदः इत्युक्ते प्राणं ददाति इत्युक्ते अन्येषां पोषणं करोति। ओके, तस्य संवर्धनं करोति। अनन्तरं वासवानुजः, वस्तुतः अत्र वामनावतारे एषः कस्यचित् अनुजः इति, सः इन्द्रस्य अनुजः इति एकः एतस्य वासवा इति अत्र वस्तुतः वासुकी इत्युक्ते आदिशेषुः, किन्तु अत्र इन्द्रः इति वदन्ति। इन्द्रस्य अनुजः इव वामनावतारे एषः आसीत् इति। वामनावतारे इन्द्रस्य अनुजः वासव अनुजः, वासवानुजः। अपां निधिः, अप इत्युक्ते जलं किल, अप इत्युक्ते जलं, जलस्य निधिः इत्युक्ते समुद्रः, समुद्रस्वरूपः विष्णुः इति। अधिष्ठानं, सर्वभूतानाम् आश्रयस्थानम्। ओके, आश्रयम् एषः एव, सर्वे एतस्मिन् एव निवसन्ति, अतः अधिष्ठानम्। अप्रमत्तः, अप्रमत्तः, अप्रमत्तः इत्युक्ते जानन्ति किल, प्रमत्तः अप्रमत्तः, अप्रमत्తంగా ఉండండి అప్రమత్తంగా ఉండండి అని తెలుగు భాష इत्युक्ते जागरूकया, प्रमादः कदापि प्रमादं न करोति, प्रमादम् इत्युक्ते मिस्टेक् वा दोषः इति, प्रमादः इत्युक्ते। अप्रमत्तः इत्युक्ते सर्वदा जागरूकः तिष्ठति। ओके, सर्वदा। ओके, इत्युक्ते अप्रमत्तः इतोपि कदापि प्रमादं न करोति, मिस्टेक् न करोति। प्रतिष्ठितः, सः तस्य महिमा यदस्ति, तस्य शक्तिः यदस्ति, तस्मिन्नेव सः निवसति। तस्य शक्तिः यदस्ति तस्मिन्नेव सः निवसति, स्वमहिम्नि एव तिष्ठति। प्रतिष्ठितः। अच्युतः, भावविकाराः न सन्ति इत्युक्ते एवं दशः सन्ति किल अस्माकं, बाल्यं, यौवनं, वृद्धाप्यं, बाल्य यौवन कौमार, ओके, तत् आश्रमः इति न, अत्र एतत् केवलं इत्युक्ते जननं, वर्धनं, ओके, वृद्धाप्यं, मरणम् इत्यादि विकाराः न सन्ति। ओके इति, अतः अच्युतः। प्रथितः, सृष्टिकार्यं कृत्वा कार्येषु प्रसिद्धः। प्राणः, प्राणस्वरूपः, प्राणः इत्युक्ते अस्माकं वायुः, अस्माकं श्वास। प्राणदः इत्युक्ते एवं सर्वानपि एतत् प्राणं दत्त्वा इत्युक्ते तेषां वर्धनं करोति, संरक्षणं करोति। वासवानुजः, वामनावतारे इन्द्रस्य अनुजः। ओके इति, वासवः इति इन्द्रः इति। ओके, अपां निधिः इत्युक्ते समुद्रस्वरूपः। अधिष्ठानम् इत्युक्ते आधारः, कस्य आधारः, सर्वेषां प्राणिनामपि आधारः। आधारस्थानं, सर्वेषां प्राणिनाम् आधारस्थानम् एषः एव। अप्रमत्तः, सर्वदा जागरूकः भवति, प्रमादं न करोति। प्रतिष्ठितः, ओके, स्वस्मिन् एव सः तिष्ठति, सः यत् शक्तिः अस्ति तस्यां शक्तौ एव सः निवसति इति। एतावदेव अहम् उक्तवती, अतः एतदेव करोमि।